वागर्थावेशं पृक्तो वागर्थपितृत्ते जगतः पितृ वन्दे पार्वती परमेश्वरु। मान्यवर सचिव महोदय एवं सम्मानीय प्रधानाचार्य महोदय के निर्देशानुसार घर से कक्षाओं के संचालन क्रम में मैं डॉक्टर चंद्रभान त्रिपाठी आज शास्त्री तृतीय वर्ष के छात्रों को मालविकाग्नि मित्रम नाटक से सप्रसंग व्याख्या उद्धृत करा रहा हूँ, जो छात्रों के लिए हितकारी है। छात्रों परीक्षा में किन्हीं दो श्लोकों की सप्रसंग व्याख्या करनी है ऐसा पूछता है, तो 60 नंबर का जो कि मालविकाग्नि मित्रम नाटक है, इसमें 20-20 नंबर का 2 सप्रसंग व्याख्या होगा और 20 नंबर का एक कोई दीर्घोत्तरीय प्रश्न होगा, जिसे मालविकाग्नि मित्रस्य नाटक सारांशो लिख्य है अथवा मालविकाग्नि मित्रे अग्निमित्रस्य मालिकायाः वा चरित्रचित्रणं क्रियताम्। तो पहले मैं 2 श्लोकों की व्याख्या आपके सामने रख रहा हूँ। इसमें जब सप्रसंग व्याख्या पूछा है तो लिखा जाए कि प्रस्तुतो यम श्लोक है कविकुलगुरुः महाकवि कालिदासस्य दीपशिखोपाधिभूषितस्य श्रृंगाररसप्रवर्तकस्य कविकुलगुरुः महाकवि कालिदासस्य विश्ववन्द्य महाकवि कालिदासस्य नाटकम् अभिज्ञान मालविकाग्नि मित्रम नाटकस्य प्रथमंकात् उद्धृतोऽस्ति। नाटकेऽस्मिन् अग्निमित्रस्य मालिकायाश्च प्रेमालापः विद्यते। श्लोकोऽस्ति देवानामिदमामनन्ति मुनयः शान्तं कर्तुं चाक्षुषं रुद्रेणेदमुमाकृतव्यतिकरे स्वाङ्गे विभक्तं द्विधा त्रैगुल्योद्भवमत्रिलोकचरितं नानारसं दृश्यते नाट्यं भिन्नरुचिर्जनस्य बहुधाप्येकं समाराधकम्। प्रस्तुते श्लोकेऽस्मिन् गणदासः अस्य नाटकस्य एकः पात्रः, यः मालविकां नाट्यशिक्षां ददति, नाट्यं प्रशिक्षयति। सः गणदासः नाट्याचार्यः रंगमंचे प्रविश्य नाटकस्य महत्त्वं प्रतिपादयति। प्रथमं सः वदति कामं खलु सर्वस्यापि कुलविद्या बहुमता। कामं खलु यद्यपि निश्चयेन सर्वेषां विद्यावतां जनानामपि वंशपरम्परागता विद्या सम्मानपात्रं वर्तते। सर्वेषां मनसि स्वकुलविद्यां प्रति आदरभावना विद्यते एव। अस्माकं नाट्यं प्रति नाटकं प्रति मिथ्यागौरवम् अनुचितं समादरभावना नास्ति। ममपि नाटकं समादरणीयश्रेणौ विद्यते। कथं देवानामिदमामनन्ति मुनयः शान्तं च कर्तुं चाक्षुषम्। मुनयः इदं देवानां कान्तं चाक्षुषं कर्तुम् आमनन्ति। रुद्रेण इदम् उमाकृतव्यतिकरे स्वाङ्गे द्विधा विभक्तम्। अत्र त्रैगुण्योद्भवं नानारसं लोकचरितं दृश्यते नाट्यं भिन्नरुचेः अपि जनस्य बहुधा एकं समाराधनम् अस्ति विशेषः। तद् व्याख्या यथा
गणदासः वदति यत् मुनयः नाट्यशास्त्रप्रवर्तकाः भरत मतंगादयः ऋषयः। यद्यपि नाट्यशास्त्रस्य आद्यप्रवर्तकः आचार्य भरतमुनिरेव, परन्तु मतंगप्रभृतयः अन्येपि ऋषयः संजाताः ये नाट्यशास्त्रस्य उपदेशं दत्तवन्तः। तो मुनयः नाट्यशास्त्रप्रवर्तकाः भरत मतंगप्रभृतयः नाट्याचार्याः। इदं नाट्यं देवानाम् इन्द्रादीनां सुराणां शान्तं सौख्यं चाक्षुषं चक्षुषा अनुभाव्यं नेत्रदर्शनीयं यज्ञं कर्तुं यज्ञम् आम्नन्ति उपदिशन्ति। रुद्रेण भगवता शंकरेण उभया पार्वत्या कृतः सम्पादितः व्यतिकरः सम्बन्धी यशसः तस्मिन् पार्वती नित्याश्लिष्टे स्वांगे आत्मशरीरे द्विधा लास्य तांडव स्वरूप प्रकारद्वयेन विभक्तम्। प्रथमं तु लास्यम् अन्यं तु तांडवं, द्विरूपेण प्रकारद्वयेन विभक्तम्। अस्मिन् नाट्ये त्रैगुल्योद्भवं त्रयाणां गुणानां समाहारः त्रिगुणम् एव त्रैगुल्यं। तस्मात् उद्भवः यस्य त्रिगुणात्मकं रजतं शतरजतम् इति त्रिगुणात्मकं लोकचरितं मानवाचरणं नानारसं विभिन्नरसयुक्तं दृश्यते, ज्ञायते, प्राप्यते। तदेवं नाट्यं नटनप्रयोगः भिन्नरुचेः विविधाभिलाषस्य अपि जनस्य मानवस्य बहुधा प्रायः एकम् अद्वितीयं समाराधनं मनोरञ्जनं भवतीति। अत्र द्रष्टव्यं यत् श्लोकेऽस्मिन् उमा व्यतिकरी उमया भगवत्या पार्वत्या कृतः व्यतिकरः यस्य सः तस्मिन् सप्तमी तत्पुरुषः विद्यते। त्रैगुल्योद्भवं त्रयाणां गुणानां समाहारः त्रिगुणम्। त्रिगुणमेव त्रैगुल्यं, तस्मात् उद्भवः यस्य सः षष्ठी तत्पुरुषः वर्तते। भिन्नरुचेः भिन्ना रुचयो यस्य सः षष्ठी तत्पुरुषः। भावार्थः किं? तो नाट्यशास्त्रप्रवर्तका मुनयः भरतादयः कथयन्ति यत् इदं नाट्यम् इन्द्रादीनां सुराणां नेत्रदर्शनीयं यज्ञमस्ति। महादेवः भगवान् शंकरः मया सह विवाहं कृत्वा अर्धनारीश्वररूपेण लास्यताण्डवरूपेण विभक्तं द्विधा कृतम्। अस्मिन् नाट्ये त्रयो गुणा दृश्यन्ते। शतरजतम् इति त्रयो गुणाः दृश्यन्ते। विभिन्नरसेषु मानवचरितानि दृश्यन्ते। अतः भिन्नरुचीनां लोकानां विनोदः अनया नाट्यकलया अनायासेनैव सम्पद्यते भवति इति। नाट्येऽस्मिन् उल्लेखालङ्कारः अस्मिन् पदे उल्लेखालङ्कारः नाट्यस्य बहुविधं वर्णनमस्ति। शार्दूलविक्रीडितछन्दमभिवद्यते। सूर्यास्वैर्मशजास्तताः सगुर्वः शार्दूलविक्रीडितं सूर्यास्वैर्मशजास्तताः सगुरवः शार्दूलविक्रीडितम् इति। अन्यच्च मया व्याख्यायते तर्हि तत्रापि एवमेव व्याख्या करणीया अस्ति यत् तत्रापि उल्लेखनीयं वर्तते यत् प्रस्तुतोऽयं श्लोकः कविकुलगुरुः महाकवि कालिदास कविताकामिनी विलासस्य महाकवि कालिदासस्य
दीपशिखोपाधि विभूषितस्य श्रृंगारस प्रवर्तकस्य महाकवि कालिदासस्य मालविकाग्निमित्रस्य द्वितीयांकात् उद्धृतोऽस्ति प्रस्तुते श्लोके अस्मिन् राजा अग्निमित्रः मालविकां प्रति तस्य सौन्दर्यस्य वर्णनं करोति, तस्य सौन्दर्यं वर्णयति। आत्मगतम मनी हृदयगतं कथ्यते। यत् वस्तु नायकः नटः नायकः वा स्वात्मनि हृदये चिन्तयति तत् न आत्मगतम् इति कथ्यते नाट्यशास्त्रदृष्ट्या। राजा वदति यत् अहो सर्वस्थानानवद्यता विशेषस्य तथा हि प्रस्तुते श्लोकेऽपि शार्दूलविक्रीडितछन्दः विद्यते। पश्यतां तावत् दीर्घाक्षं शरदिन्दुकान्तिवदनं बाहूनतावंशयोः संक्षिप्तं निबिडोन्नतस्तनमुरः पार्श्वं प्रमिष्टे इव मध्यः पाणिमितोन्नितं विजघनं पादावरालाङ्कुली छन्दो नर्तयितुर्यथा इव मनसि श्लिष्टं तथा स्यावपुः। भावार्थं विलुप्तं तावत् अन्वयः करणीयः। अन्वयः वदनं दीर्घाक्षं शरदिन्दुकान्तिवदनं वदनं दीर्घाक्षं शरदिन्दुकान्ति च बाहु अंशयोः नतौ नतावंशयोः बाहु नतौ अंशयोः नतावंशयोः बाहुः अंशयोः नतौ संक्षिप्तं निबिडोन्नतस्तनमुरः उरः निबिडोस्तन निबिडोन्नतस्तनं संक्षिप्तं च पार्श्वे प्रमिष्टे इव। मध्यमपाणिमितः जघनम् अभिमतं पादौ आरालाङ्गुली नर्तयितुः मनसि यथा छन्दः तथा एव अस्या वपुः श्लिष्टम् इति अन्वयः। व्याख्या यथा अहो आश्चर्यं रूपविशेषस्य आकृतिलावण्यस्य सर्वस्थानात् अनवद्यता सर्वेषु स्थानेषु सकलेषु अङ्गेषु अनवद्यता पवित्रता सौन्दर्य युक्ताङ्गेषु यत् रामणीकं तत् आश्चर्यकरम्। कथम् अस्याः मालविकायाः वदनं मुखं दीर्घाक्षं दीर्घे अक्षरे यस्त्र तत् दीर्घाक्षं विशाललोचनं। शरदिन्दुकान्तिः शरत्कालीनि चन्द्रवत् कान्तिः यस्याः शारदचन्द्रतुल्यं तथा च बाहौ भुजौ अंशयोः अस्कन्धयोः नतौ नम्रौ उरः वक्षस्थलं निबिडोन्नतस्तनं पीनोन्नतस्तनमण्डलं संक्षिप्तं संकुचशाली पार्श्वे उदरपार्श्वभागौ प्रमिष्टे इव पाणिना परिमार्जिते इव मध्यः कटिप्रदेशः पाणिमितः मुष्टिमात्रे ज्ञेयः जघनं मृदेशः अमितं विशालं पादौ चरणौ आरालाङ्गुली वक्राङ्गुली नर्तयितुः नित्याचार्यस्य गणदासस्य मनसि हृदये यथा छन्दः यादृशो अभिप्रायः तथैव तेनैव प्रकारेण अस्याः मालिकायाः वपुः शरीरं सृष्टं
शिक्षाभ्यासिना प्रायोजितम्। प्रकृतिसुन्दर्या अस्या मालविकायाः नाट्याचार्योपदेशकारणात् भावसमादेशात् समीरितं रूपमिति भावः। यथा कवि में अभिज्ञानशाकुन्तलनाटकेऽपि शकुन्तलां प्रतिवदति। चित्रे निमिष्य परिकल्पित सत्ययोगात् रूपोच्चयन मनसा विधिना कृतानु। तथा च सरसिजमनिविद्धं शैवलेनापि रम्यं मलिनमपि हिमांशोर्लक्ष्मलक्ष्मीं तनोति। इदमधिकमनुज्ञा बलकलेनापि तन्नि किमी मधुराणां मण्डनं नाकृतीनाम्। एवमेव अत्रापि राजा मालविकां दृष्ट्वा मनसि चिन्तयति। अत्र काव्यलिङ्गम् उपमा उत्प्रेक्षात् प्रभृति अलङ्काराणां शङ्करोऽलङ्कारः, प्रभृति अलङ्कारे संयुक्तः शङ्करः अलङ्कारः शार्दूलविक्रियच्छन्दं च वर्तते। भगवतः महाकवि कालिदासस्य नायकस्य नायिकां प्रति एतादृशीं चिन्तनं प्राचीनतमम् अस्ति। सः कविः शृङ्गाररसस्य प्रवर्तकः कथ्यते। सः शृङ्गारप्रियः इति कथ्यते। कुत्रचित् कापि कामिनी गच्छति सम्मुखतः आगतस्य कश्चित् युवकस्य परीक्षणं करोति, तां दर्शयति, पुनश्च नेत्रं निमीलयति। कुत्रचित् गते सति पुनः भूयः परावर्तनं कृत्वा तमवलोकयति। कवि कथयति कि नयनविशिकैर्हत्वा कतिचित् पदानि नयनविशिकैर्हत्वा गत्वा कतिचित् पदानि हरलाक्षि। नयनविशिकैर्हत्वा गत्वा कतिचित् पदानि हरलाक्षि। जीवति जीवा न किंवा भूयः पुनः भूयो भूयो लोकयति। कतिचित् गत्वा पुनः मस्तकं में परिवृत्य दर्शयति मम नयनविशिकैः नयनबालैः हतानन्तरं स जीवति मृतवा इति शृङ्गारस्य पराकाष्ठा वर्तते। तं श्लोकं श्रुत्वा जवनिका मध्ये स्थिता मालविकापि उपगानं कृत्वा चतुष्पद वस्तु गायति। मालविकायाः गानं यथा हिंदी भाषायां दुर्लभ है यह मेरा प्रीतम हृदय छोड़ उसकी आशा, बामा पांग फड़कता मेरा अतः बद रही कुछ आशा, बहुकाल का देखा प्रीतम कैसे उसको अपनाऊं, पराधीन अपने को प्रियतम तुझमें त्रिषित गिना पाऊं। पहले आलाप भरकर 4 पदों वाला वह गाना गाती है। अस्य व्याख्या अनेन प्रकारेण भविष्यति। अस्यापि प्रसंगः सैव भविष्यति यत्पूर्वं मया उक्तं। प्रसंगिकं कथनीयं भविष्यति यत् प्रस्तुते श्लोके मालविका स्वात्मगतं भावं प्रकाशयति। यथा हे हृदय प्रिया मे दुर्लभः तस्मिन् निराशं भव, अहो मे वामकः अपाङ्गकः किम् अपि स्फुरति, एषा चिरदृष्टः सः कथम् अनुमेतव्यः नाथ, पराधीनां मां त्वयि सतिश्रुतां गणय। व्याख्या यथा भो हृदय हे मन, प्रियः प्राणबन्धुर्जनः मे मम दुर्लभः दुष्प्राप्यः, तस्मिन् एतादृशी प्रियतमे निराशं भव, आशाशून्यं जायस्व। अहो आश्चर्यं मे मदीयः वामकः दक्षिणेतरः अपाङ्गं नेत्रप्रान्तभागं किमपि किञ्चिदपि प्रस्फुरति।
ज्योतिषे शास्त्रीय निर्देशेन अयं शुभकरः। वामाङ्गायाः नायिकायाः वामाङ्गस्फुरणं शुभकरं प्रियतममिलनस्य प्रीतमिलनस्य संकेतः स्पन्द्यते। एषः अयं चिरदृष्टः पूर्वकालावलोकितः स प्रियतमः कथं केन प्रकारेण उपनेतव्यः प्राप्तव्यः नाथ प्रियतम पराधीनां परतन्त्रां माम् त्वयि भवतु मनसि सतृष्णां प्रबलाभिलाषां गणय अवधारणे। अत्र काव्यलिङ्गालङ्कारः विप्रलम्बशृङ्गाररसः रसश्च। एवम् अद्य मया व्याख्यायितम् अपरस्मिन् घटिकायां गुणस्य साहित्यदर्पणोक्तदिशा गुणस्य निर्धारणं करोमि इति।